सर्वेभ्यः सुप्रभातम्। तर्कभाषा कक्षां प्रति भवतां सर्वेषां हार्दं स्वागतम्। अत्र वयम् अस्यां कक्षायां केशवमिश्रप्रणीतस्य तर्कभाषाग्रन्थस्य विषये अध्ययनं कुर्मः। आदौ मङ्गलश्लोकं पठामः। मङ्गलश्लोकः अत्र अस्ति। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छति अलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयैषा। पुनः पठामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयैषा। अत्र मङ्गलश्लोके ग्रन्थकारः एवं वदति, यः न्यायनये प्रवेशं वाञ्छति, प्रवेशम् इच्छति, तादृशस्य कृते तर्कभाषा प्रकाश्यते, मया प्रकाश्यते इति ग्रन्थकारः वदति। यथा तर्कसङ्ग्रहग्रन्थेपि वयं स्मरामः, बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति। बालानाम् इति तत्रापि उक्तमस्ति। अत्रापि सः वदति श्लोकस्य आरम्भे एव बालोऽपि इति। सामान्यतः न्यायशास्त्र अध्ययनकाले बालः इत्यनेन अल्पवयस्कः इति अर्थः न स्वीक्रियते। बालः इत्यस्य अधीतकाव्यव्याकरणकोशाधिमान् अनधीततर्कशास्त्रः बालः इति उच्यते। अत्रापि तथैव स्वीकरणीयं। यः बालः न्यायनये प्रवेशं वाञ्छति, न्यायशास्त्रे प्रवेशं वाञ्छति, इच्छति, अल्पेन श्रुतेन, अल्पेन प्रयत्नेन इति वक्तुं शक्नुमः, सः तादृशस्य बालस्य कृते तर्कभाषा मया प्रकाश्यते, तस्य कृते, तस्मै मया तर्कभाषा प्रकाश्यते। कथं प्रकाश्यते? संक्षिप्य, संक्षेपेण एषा तर्कभाषा प्रकाश्यते इति मङ्गलश्लोकस्य अर्थः। अत्र यदि वयं तर्कभाषायाः विषयम् अवलोकयामः, अत्र वयं द्रष्टुं शक्नुमः तर्कभाषाग्रन्थे के विषयाः भवन्ति इति। तर्कभाषाग्रन्थे एवं तस्य निरूपणप्रकारः अस्ति। तद्वयम् अग्रिमपुटे द्रष्टुं शक्नुमः।
अत्र प्रथमं सूत्रमस्ति प्रमाणप्रमेय संशयप्रयोजन दृष्टान्तसिद्धान्त अवयवतर्क निर्णयवादजल्पवितण्डा हेत्वाभास छलजाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। एषः यः क्रमः अस्ति न्यायसूत्रस्य, एतत् प्रथमं न्यायसूत्रम्। न्यायसूत्रस्य यः क्रमः अस्ति नाम आदौ प्रमाणनिरूपणं, ततः प्रमेयनिरूपणं, ततः संशयनिरूपणम्, एवं क्रमेण अस्मिन् तर्कभाषाग्रन्थे अपि निरूपणप्रक्रिया अस्ति। तदेव वयम् अत्र आदौ दृष्टवन्तः। अत्र यदि अनुक्रमणिकायां वयं पश्यामः आदौ तथैव दर्शितमस्ति। आदौ उपोद्घातः, ततः पदार्थनिर्देशः, ततः प्रमाण इति। अत्र आदौ एव प्रमाणं कुतः स्वीकृतम् इति प्रश्नस्य उत्तरम् अधुना अस्माभिः ज्ञातं। यतः न्यायसूत्रं तथैव आरब्धमस्ति प्रमाणप्रमेय इत्यादिरूपेण। अतः प्रथमं प्रमाणलक्षणं वदति। प्रमाणलक्षणं यदा उक्तं तत्सम्बद्धाः ये विषयाः सन्ति ते सर्वे तेन वक्तव्याः, अपतिताः। तदनन्तरं सः प्रमेयं स्वीकरोति। किन्तु प्रमेयम् इति कथनपर्यन्तं महान् भागः एव तत्र उक्तः भवति। अतः आदौ अग्रे अत्र वयं प्रमेयम् इति द्रष्टुं शक्नुमः। तदनन्तरं प्रमाणप्रमेय इति कथन अनन्तरं सः संशय प्रयोजन दृष्टान्त सिद्धान्त इति तेन क्रमेण अन्ते छलजाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति सूत्रं वदिष्यति अग्रे। अत्र एतस्य ग्रन्थस्य प्रयोजनं निःश्रेयसाधिगमः नाम मोक्षप्राप्तिः इति मतमस्ति। तत्त्वज्ञानात् निःश्रेयसाधिगमः इति। निःश्रेयसः नाम मोक्षः। सर्वेषामपि दर्शनानां मोक्षः एव मुख्यं प्रयोजनं। स च मोक्षः साक्षात् न प्राप्यते इत्यतः एवं पदार्थतत्त्वज्ञानं यदा प्राप्यते पदार्थतत्त्वज्ञानेन आत्मतत्त्वज्ञानम्, आत्मतत्त्वज्ञानेन मोक्षः इत्येवं क्रमः न्यायशास्त्रे अस्ति। अत्र मङ्गलश्लोकं वयं पठितवन्तः। पुनरेकवारं मङ्गलश्लोकं पठित्वा अग्रे पठामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा इति तर्कभाषाग्रन्थस्य अयं मङ्गलश्लोकः। अत्र व्याख्यानेपि वयं द्रष्टुं शक्नुमः। न्यायः इति पदस्य अर्थः उपन्यस्तः। नीयते विवक्षितः अर्थः येन इति न्यायः। न्यायनये इति उक्तं, तत्र न्यायपदस्य व्याख्यानं कृतमस्ति। नीयते विवक्षितः अर्थः येन। विवक्षितः इत्यस्य वक्तुम् इष्टः इति अर्थः। तादृशः अर्थः येन नीयते प्राप्यते सः न्यायः इति। तर्कभाषा इति ग्रन्थस्य नाम। तस्य व्याख्यानं करोति तर्काः न्यायशास्त्रयुक्तयः भाष्यन्ते प्रतिपाद्यन्ते अस्मिन् इति तर्कभाषा। तर्कः इत्यस्य न्यायशास्त्रयुक्तिः इति अर्थः अत्र उक्तः।
भाष्यन्ते प्रतिपाद्यन्ते। अत्र ग्रन्थस्य नाम तर्कभाषा इति अस्ति, अतः तस्य विवरणं करोति। तर्कः इत्यस्य न्यायशास्त्रयुक्तिः, तर्काः न्यायशास्त्रयुक्तयः। भाष्यन्ते उच्यन्ते नाम प्रतिपाद्यन्ते अस्मिन् ग्रन्थे इत्यतः अयं ग्रन्थः तर्कभाषा इति अभिधानं लभते। तदनन्तरं न्यायदर्शनस्य प्रथमं सूत्रम् अत्र उपन्यस्य, तद्विषये एकैकशः अग्रे वदिष्यति ग्रन्थकारः। न्यायसूत्राणि गौतमेन प्रणीतानि इति वयं जानीमः। तेषां न्यायसूत्राणाम् एतत् प्रथमं सूत्रं। प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयव तर्क निर्णय वाद जल्प वितण्डा हेत्वाभास छल जाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति न्यायस्य आदिमं सूत्रम्। न्यायस्य इत्यस्य न्यायसूत्राणां मध्ये इत्यर्थः। गौतमप्रणीतानां न्यायसूत्राणां मध्ये एतत् आदिमं प्रथमं सूत्रम्। विवरणं ग्रन्थकारः स्वयं करोति। अस्य अर्थः प्रमाणादि षोडशपदार्थानां तत्त्वज्ञानात् मोक्षप्राप्तिः भवति इति। निःश्रेयस अधिगमः इति उक्तम्। निःश्रेयसः नाम मोक्षः। मोक्षप्राप्तिः भवति, अधिगमः प्राप्तिः भवति इति एतस्य सूत्रस्य अर्थः। एकैकस्य पदस्य कः अर्थः इति अग्रे अस्मिन् ग्रन्थे एव विवरणम् अस्ति, अतः अत्र इदानीं वयम् एकैकस्य पदस्य अर्थं न पश्यामः। यदा यदा सः विषयः प्राप्यते तदा अस्मिन् ग्रन्थे एव स्पष्टं तस्य विवरणं कृतमस्ति। एतत् सूत्रं पुनः पठामः। प्रमाण प्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयव तर्क निर्णय वाद जल्प वितण्डा हेत्वाभास छल जाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति सूत्रम्। अर्थः उक्तः। प्रमाणादि षोडशपदार्थानाम्, अत्र षोडशपदार्थाः उक्ताः। यदि वयं गणयामः षोडशपदार्थाः सन्ति, प्रमाण इत्यारभ्य निग्रहस्थान इति पर्यन्तम्। न्यायशास्त्रे षोडशपदार्थाः उक्ताः, अतः एतेषां प्रमाण इत्यादि षोडशपदार्थानां तत्त्वज्ञानात्, तत्त्वज्ञानस्य प्राप्त्यनन्तरं मोक्षप्राप्तिः भवति, अथवा तत्त्वज्ञानेन मोक्षप्राप्तिः भवति इति सूत्रस्य अर्थः। इदानीं सूत्रे उक्तस्य एकैकस्य पदस्य विशिष्य व्याख्यानम् अस्मिन् ग्रन्थे ग्रन्थकारः करोति। अत्र ग्रन्थकारः वदति, न च प्रमाणादीनां तत्त्वज्ञानं सम्यक् ज्ञानं तावद्भवति यावत् येषाम् उद्देशलक्षणपरीक्षा न क्रियते। यदाह भाष्यकारः त्रिविधा अस्य शास्त्रस्य प्रवृत्तिः उद्देशः लक्षणं परीक्षा च इति। तत्र उद्देशस्तु नाममात्र संकीर्तनं, तच्च अस्मिन्नेव सूत्रे कृतम्।
लक्षणं तु असाधारणधर्मः। यथा गोः सास्नादिमत्वं लक्षितस्य लक्षणम् उपपद्यते न वा इति विचारः परीक्षा। तेन एते लक्षणपरीक्षे प्रमाणादीनां तत्त्वज्ञानार्थं कर्तव्ये इति उद्देशलक्षणपरीक्षा कीदृशी भवेत् इति तस्य लक्षणमपि वदति। पूर्वम् उक्तं प्रमाणादीनां तत्त्वज्ञानं सम्यक् ज्ञानं। कस्यापि छात्रस्य शब्दः श्रूयते, कृपया सर्वे म्यूट् कुर्वन्तु। न च प्रमाणादीनां तत्त्वज्ञानं। पूर्वं किमुक्तं? पूर्वतनभागे सूत्रमेव उक्तं, तत्त्वज्ञानात् प्रमाणादिषोडशपदार्थानां तत्त्वज्ञानात् निःश्रेयस अधिगमः मोक्षप्राप्तिः भवति इति उक्तं। तद्विषये इदानीं वदति। पूर्वम् उक्तं प्रमाणादीनां तत्त्वज्ञानात् मोक्षप्राप्तिः इति पूर्वम् उक्तं। तत्र आक्षिपति सः, प्रमाणादीनां तत्त्वज्ञानं, तत्त्वज्ञानं नाम सम्यक् ज्ञानं तावत् भवति यावत् येषाम् उद्देशलक्षणपरीक्षा न क्रियते। शास्त्रे एवं प्रक्रिया अस्ति। यस्य कस्यापि विषयस्य त्रिधा विवरणम् इष्यते, उद्देशः, लक्षणं, परीक्षा च इति। उद्देशं ज्ञात्वा लक्षणं श्रुत्वा परीक्षां कृत्वा एतत् समीचीनम् इति शास्त्रकाराः निर्णयं कुर्वन्ति। इदानीं भवद्भिः उक्तम् अत्र षोडशपदार्थानां तत्त्वज्ञानात् निःश्रेयस अधिगमः मोक्षप्राप्तिः इति। किन्तु एतेषां षोडशपदार्थानां तत्त्वज्ञानं नाम सम्यक् ज्ञानं भवति इति भवद्भिः उक्तं। किन्तु उद्देशलक्षणपरीक्षादिकम् अकृत्वा कथं भवन्तः वदन्ति एतेन मोक्षप्राप्तिः भवति इति? अतः उद्देशः, लक्षणं, परीक्षादिकं कर्तव्यम्। एवम् उद्देशलक्षणपरीक्षादिकं भवेत् इति भाष्यकारेणेव उक्तमस्ति। अत्र भाष्यकारः नाम वात्स्यायनः। यदाह भाष्यकारः त्रिविधा अस्य शास्त्रस्य प्रवृत्तिः। यस्य कस्यापि शास्त्रस्य प्रवृत्तिः त्रिविधा भवति, उद्देशः, लक्षणं, परीक्षा च इति। उद्देशः नाम कः इति अत्र स्वयं वदति। तत्र उद्देशस्तु नाममात्रसङ्कीर्तनं। नाममात्रसङ्कीर्तनम् एतदस्ति, एतस्य नाम, तर्कभाषा इति ग्रन्थस्य नाम इति यदि उच्यते सः उद्देशः, ग्रन्थस्य उद्देशः। तच्च अस्मिन्नेव सूत्रे कृतं। पूर्वतनं यदि वयं सूत्रं पश्यामः, प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त इति यत् सूत्रमस्ति, अन्ते किमुक्तं सूत्रे? निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयस अधिगमः, निःश्रेयस अधिगमः मोक्षप्राप्तिः इति उद्देशः अत्र सूत्रे एव उक्तः। तदेव सः कथयति। तच्च अस्मिन्नेव सूत्रे कृतम्। उद्देशः नाम कः? नाममात्रसङ्कीर्तनं।
प्रमाणप्रमेय इति षोडशपदार्थाः उक्ताः। तेषां नामसङ्कीर्तनं नामकथनं कृतम्। अतः उद्देशः स्पष्टः एव। एतद् वस्तुतः उद्देशस्य लक्षणम्। एतद् अस्माभिः स्मरणीयं। सर्वत्र समग्रे शास्त्रे उद्देशः नाम कः इति प्रश्ने अस्माभिर्वक्तव्यं नाममात्रसङ्कीर्तनम् उद्देशः। अस्य ग्रन्थस्य उद्देशस्तु कः? यः सूत्रे उक्तः तच्च अस्मिन्नेव सूत्रे कृतं। कस्मिन् सूत्रे? प्रमाणप्रमेय इति सूत्रे। नाम उक्तं सर्वेषां। प्रमाणप्रमेय इति सर्वेषां षोडशपदार्थानां नामसङ्कीर्तनं कृतम्। अतः उद्देशस्तु स्पष्टः। भाष्यकारेण यदुक्तं त्रिविधा अस्य शास्त्रस्य प्रवृत्तिः इति। उद्देशः, लक्षणं, परीक्षा च इति। उद्देशः अस्माभिः ज्ञातः। एतद् लक्षणं सर्वेषु शास्त्रेषु अपि युज्यते। अत्र इदानीं वयं न्यायशास्त्रं पठन्तः स्मः इत्यतः न्यायशास्त्रसम्बद्धम् उद्देशं, लक्षणं, परीक्षा इत्यादिकम् अग्रे वदिष्यति। उद्देशः अस्माभिः ज्ञातः। नाममात्रसङ्कीर्तनम् तच्च अस्मिन्नेव सूत्रे कृतं। प्रमाणप्रमेय इति षोडशपदार्थाः उक्ताः। इदानीं वदति लक्षणं। लक्षणम् इति भवति शास्त्रे। लक्षणं तु असाधारणधर्मः। यस्य कस्यापि वस्तुनः लक्षणम् इति यदि वक्तव्यं तद् लक्षणं नाम कीदृशं भवति इति चेत् सः वदति लक्षणं तु असाधारणधर्मः। यथा गोः सास्नादिमत्वम्। गौः वयं जानीमः, प्रसिद्धा अस्ति गौः। सास्नादिमत्वं। गोः कण्ठसमीपे यः भागः भवति सः भागः सास्नादिः इति उच्यते। सः तादृशः विशिष्टः कण्ठभागः, कण्ठस्य अधोभागः अन्येषां प्राणिनां न भवति। सः गोः असाधारणधर्मः। गजे वा अश्वे वा तादृश सास्नादिमत्वं न भवति। अतः सः गोः असाधारणधर्मः, सास्नादिमत्वं। तदेव गोः लक्षणम् इति उच्यते। गौः इति यदा कश्चित् वदति तदा कीदृशम् इति यदि प्रश्नः क्रियते सास्नादिमत्वं गोः लक्षणम् इति नैयायिकाः वदन्ति। यतः सास्नादिमत्वम् अन्येषु प्राणिषु न भवति, तच्च गवि एव। अतः तद् गोः लक्षणं, स च असाधारणधर्मः। असाधारणधर्मः इत्यस्य अर्थः अन्येषु अविद्यमानः धर्मः। गजे वा अश्वे वा अन्येषु प्राणिषु वा यः धर्मः नास्ति, सास्नादिमत्वं गवि एव अस्ति, सः असाधारणधर्मः गोः लक्षणं। गोः लक्षणं किम् इति प्रश्ने सति सास्नादिमत्वं गोः लक्षणम् इति वक्तुं शक्नुमः। अतः इदानीम् उद्देशः, लक्षणम् उक्तं। परीक्षा इति तृतीयम्। परीक्षा कीदृशी भवति इति सः वदति स्वयमेव। लक्षितस्य लक्षणम् उपपद्यते न वा इति विचारः परीक्षा। अत्र अस्माभिः मूलभूतं
मूलभूतः विषयः ज्ञातव्यः। लक्षणम् इति उक्तं, नाम लक्षणम् इति पदस्य सामान्यतः अर्थं वयं जानीमः। अत्र उक्तमपि असाधारणधर्मः इति। शास्त्रे सामान्यतः लक्ष्यं लक्षणम् इति भवति। लक्ष्यम् इत्यस्य उदाहरणम् इति सामान्यतः अर्थं स्वीकर्तुं शक्नुमः। यथा अत्र गौः इति स्वीकृतं। गौः लक्ष्यं। लक्ष्यं यद्भवति तस्य किञ्चित् लक्षणं भवति। सास्नादिमत्वम् इति गोः लक्षणम्। अतः लक्ष्यं लक्षणम् इति शास्त्रे द्विधा विभागः भवति। लक्षणं तु असाधारणधर्मः। लक्षणं कीदृशं भवेत् इत्युक्ते असाधारणधर्मः भवेत्। गौः यदि वयं गौः इति विषयं वयं यदि स्वीकुर्मः, गौः लक्ष्यं, लक्ष्या गौः, लक्षणं तस्य सास्नादिमत्वम्। एतयोः परस्परं समन्वयः भवति वा इति ज्ञातव्यम् अस्माभिः। तदेव सः कथयति, लक्षितस्य लक्षणम् उपपद्यते न वा इति विचारः परीक्षा। लक्षणं यदुक्तं, लक्षणानि बहूनि भवन्ति शास्त्रे। अत्र अस्माभिः उदाहरणरूपेण सास्नादिमत्वं गोः लक्षणम् इति उक्तम्। लक्षणम् उपपद्यते न वा इति विचारः परीक्षा। गोः सास्नादिमत्वम् इति अस्मिन् उदाहरणे उक्तम्। अन्यत्र उदाहरणे अन्यत् उच्येत, अन्यस्य लक्षणं। यत्र कुत्रापि लक्षणम् उपपद्यते न वा, उक्तं लक्षणं सङ्गच्छते वा, कोऽपि दोषः भवति वा इति विचारः परीक्षा इति उच्यते। गोः सास्नादिमत्वम् इति लक्षणम् उक्तं। यदि सास्नादिमत्वं गोः न भवेत् तर्हि सास्नादिमत्वम् इति लक्षणं दोषयुक्तं स्यात्। अतः लक्षणम् उपपद्यते, सङ्गच्छते न वा इति विचारः आदौ करणीयः। सा एव परीक्षा इति उच्यते। तद्विषये पुनरपि अग्रे वदिष्यति। इदानीं परीक्षा कीदृशी इति परीक्षायाः लक्षणम् उक्तम्। लक्षितस्य लक्षणम् उपपद्यते न वा इति विचारः, परीक्षा इत्यस्य विवरणम्। तेन एवम् उक्तमित्यतः एते लक्षणपरीक्षे, आदौ त्रयमुक्तम्, उद्देशः, लक्षणं, परीक्षा च। उद्देशः तु नाममात्रसङ्कीर्तनं, केवलं नामकथनं। लक्षणपरीक्षे कर्तव्ये। किमर्थं कर्तव्ये? प्रमाणादीनां तत्त्वज्ञानार्थं कर्तव्ये। अतः अस्य शास्त्रस्य प्रवृत्तिः त्रिविधा: उद्देशः, लक्षणं, परीक्षा च। उद्देशः नाममात्रसङ्कीर्तनं। लक्षणपरीक्षे कर्तव्ये। लक्षणं किं? लक्षणं तु असाधारणधर्मः। परीक्षा लक्षितस्य लक्षणम् उपपद्यते न वा इति विचारः परीक्षा इति सामान्यतः विषयम् उक्त्वा अग्रे विषयं प्रविशति। प्रमाणानि इति। आदौ एव वयं यदि स्मरामः, प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वादजल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानां तत्वज्ञानात् निश्रेयस अधिगमः इति प्रथमं सूत्रम् उक्तम्। अत्र एकैकस्य पदस्य कः अर्थः इति स्वयं ग्रन्थकारः एव स्वस्य ग्रन्थे अग्रे वदिष्यति। अतः एकैकस्य पदस्य विवरणम्
आरम्भे न क्रियते। प्रथमं यत् स्वीकृतं प्रमाणम् इति। प्रमाणं नाम किम् इति एकैकशः सः व्याख्यानं करोति। आदौ प्रमाणम् इति व्याख्यानं करोति, अनन्तरं प्रमेयम् इत्यस्य व्याख्यानं करोति, ततः संशयः, प्रयोजनं, दृष्टान्तः, सिद्धान्तः, अवयवः, तर्कः, निर्णयः, वादः, जल्पः, वितण्डा, हेत्वाभासाः, छलः, जातिः, निग्रहस्थानम् इति एकैकस्यापि विषयस्य व्याख्यानम् अस्मिन् ग्रन्थे एव करिष्यति। अतः यदा तद् व्याख्यानं ग्रन्थकारः स्वयं करोति तदा एव तद्विषये वयम् अवधानं दद्मः। आहत्य अस्मिन् तर्कभाषा इति ग्रन्थे एतावन्तः एव विषयाः सन्ति। प्रमाण, प्रमेय, संशय, प्रयोजन इति 16 पदार्थाः अस्मिन् तर्कभाषा ग्रन्थे उक्ताः सन्ति। अतः अयं तर्कभाषा ग्रन्थः अत्यन्तं लघुः ग्रन्थः। बहु विषयाः अत्र नोक्ताः। अस्मिन् ग्रन्थे न्यायशास्त्रस्य अध्ययनार्थं यदपेक्षितं सामान्यज्ञानं, तादृशस्य सामान्यज्ञानस्य प्राप्तये अयं ग्रन्थः आरब्धः। अतः समग्रे तर्कभाषा ग्रन्थे एतावन्तः 16 पदार्थाः एव उक्ताः सन्ति, प्रमाण, प्रमेय इत्यादयः। निग्रहस्थानम् इति अन्ते उक्त्वा ग्रन्थस्य उपसंहारं ग्रन्थकारः करिष्यति। आदौ प्रमाणम् इति उक्तम् इति कारणात् प्रमाणम् इति विषये ग्रन्थकारः इदानीं वदति। एतावत् पर्यन्तं वयं मङ्गलश्लोकं पठितवन्तः, प्रथमं सूत्रं पठितवन्तः। उक्ते विषये यस्य कस्यापि सन्देहः अस्ति चेत् इदानीं प्रष्टुमर्हन्ति। अनन्तरं वयं प्रमाणम् इति विषयं स्वीकुर्मः। यदि सन्देहः नास्ति तर्हि वयं प्रमाणम् इति विषयं स्वीकुर्मः। तत्र प्रमाणम् इति प्रथमं विषयं सः स्वीकरोति। प्रमाणानि इति। प्रमाणानि बहूनि भवन्ति, एकैकशः सः व्याख्यानं करोति। तत्रापि प्रथमम् उद्दिष्टस्य प्रमाणस्य तावत् लक्षणमुच्यते। अस्मिन् ग्रन्थे बहवः विषयाः सन्ति। तत्रापि तेषु विषयेषु अपि प्रथमम् उद्दिष्टस्य प्रमाणस्य बहवः विषयाः उक्ताः सूत्रे। प्रमाण, प्रमेय इति 16 पदार्थाः सन्ति इति उक्ताः। तथा उक्तं चेदपि प्रथमम् उद्दिष्टं किं? प्रथमं किम् उक्तं? प्रमाण इति प्रथमं प्रमाणपदम् उक्तं। प्रथमम् उद्दिष्टम्। उद्देशः नाम कः इति अस्माभिः पठितमस्ति। नाममात्रसङ्कीर्तनम् इति। प्रथमम् उद्दिष्टं। प्रथमं किं वक्तुमिष्टं ग्रन्थकारेण? प्रमाणं वक्तुमिष्टम्। अतः एव सूत्रेपि प्रमाण, प्रमेय इति प्रमाणम् इति
पदम् उक्तम्। अतः प्रथमम् उद्दिष्टं किं? प्रथमं वक्तुमिष्टं प्रमाणं। प्रमाणं नाम किं? यथा पूर्वम् उक्तम्, उद्देशः उक्तः, लक्षणम् इदानीं वक्तव्यं। कस्य लक्षणं वक्तव्यं? प्रथमम् उद्दिष्टस्य प्रमाणस्य लक्षणम् उच्यते। प्रमाकरणं प्रमाणम्। अत्र प्रमाणं लक्ष्यं, प्रमाकरणं लक्षणं। ननु प्रमायाः करणं चेत् प्रमाणं, तर्हि तस्य फलं वक्तव्यं। करणस्य फलवत्वनियमात् सत्यं प्रमैव फलं साध्यमित्यर्थः। यथा छिदाकरणस्य परशोः छिदैव प्रमाणम् इति पङ्क्तिः मया पठिता अत्र। अत्र प्रमाणम् इति पदमुक्तं। प्रमाणम् इति अस्ति। अत्रैव सः ग्रन्थकारः स्पष्टं लिखति, अत्र प्रमाणं लक्ष्यं। प्रमाणम् इति विषये वयम् अत्र वदन्तः स्मः। प्रमाकरणं प्रमाणम्। प्रमाणं नाम किम् इति प्रश्ने सति प्रमाकरणं प्रमाणम्। प्रमा इति पदस्य कः अर्थः इति अग्रे वयम् अत्रैव शीघ्रमेव पश्यामः। तदिदानीमेव अहं वदामि। प्रमाकरणं प्रमाणम्। अत्र अस्माकं सन्देहः भवति। प्रमाणम् इति उक्तं, तस्य लक्षणं प्रमाकरणम् इति उक्तं। प्रमाणं लक्ष्यं, प्रमाकरणं लक्षणं। यथा गोः सास्नादिमत्वं लक्षणं, गौः लक्ष्या गौः, सास्नादिमत्वं लक्षणं। तथैव अत्र प्रमाणं लक्ष्यं, प्रमाकरणं लक्षणम्। अस्माकं प्रश्नः भवति, प्रमा इत्यस्य पदस्य अर्थः कः इति। यदि वयम् अत्र अग्रिमपुटे पश्यामः, यथार्थ अनुभवः प्रमा। प्रमा इति पदस्य अर्थः यथार्थ अनुभवः। यस्य कस्यापि वस्तुनः यथावत् ज्ञानं यदि प्राप्यते, सः यथार्थ अनुभवः प्रमा इति उच्यते। अतः पूर्वम् अस्माभिः यदिदानीं पठ्यमानमस्ति प्रमाकरणम् इति, प्रमा इति पदस्य अर्थः स्वयं ग्रन्थकारेण अत्र उक्तः, यथार्थ अनुभवः प्रमा इति। प्रमा इत्यस्य यथार्थ अनुभवः इत्यर्थः। नाम सामान्यतः निश्चयज्ञानम् इति वक्तुं शक्नुमः। अत्र पुरतः पुस्तकमस्ति इति अस्माकं यथार्थ अनुभवः, सा एव प्रमा। अतः प्रमा अत्रापि प्रमा इत्यस्य लक्षणं यथार्थ अनुभवः इति। सः इदानीं वदति प्रमाकरणं प्रमाणम् इति। एतादृशस्य यथार्थ अनुभवस्य करणं यत् भवति, नाम येन अयं यथार्थ अनुभवः अथवा निश्चयज्ञानं प्राप्यते, तदेव प्रमाणम्। वयं सामान्यतः ज्ञातुं शक्नुमः, अत्र पुस्तकम् अस्ति इति मया उदाहरणम् उक्तं। पुस्तकमस्ति इति कथम् अस्माभिः ज्ञायते? पुस्तकं दृश्यते। अतः दृश्यते इति कारणतः पुस्तकमस्ति इति ज्ञानं वयं प्राप्नुमः। तत् प्रत्यक्षप्रमाणम् इति अग्रे वदिष्यति, अग्रे पश्यामः।
किन्तु अत्र प्रमाणम् इति पदमुक्तं। प्रमा इत्यस्य अर्थः यथार्थज्ञानं। यथार्थज्ञानं येन प्राप्यते तदेव प्रमाणम्। तत् प्रमाणम् इत्यादि कीदृशमिति अग्रे विवरणं भविष्यत्येव। आदौ अस्माभिः एतावत् अवगन्तव्यं प्रमाणम् इति विषये वदति ग्रन्थकारः। प्रमाणं नाम किं? प्रमाकरणं प्रमाणम्। अत्र उक्तं प्रमाकरणं प्रमाणम्। प्रमा नाम यथार्थज्ञानं येन उत्पद्यते तद् प्रमाणम् इति अस्माभिः ज्ञातव्यम्। प्रमाणमिति उक्तं। प्रमाणमिति अपि एकं लक्ष्यं। यतः प्रमाणस्य विषये वयम् इदानीं व्याख्यानं कुर्वन्तः स्मः। यदि प्रमाणं लक्ष्यं तर्हि लक्षणं किं तस्य इत्युक्ते प्रमाकरणम् इति तस्य लक्षणं। प्रमाणं नाम किम् इति प्रश्ने प्रमाकरणं प्रमाणम्। इदानीं ग्रन्थकारः स्वयम् आक्षेपं कृत्वा समाधानं वदति। ननु प्रमायाः करणं चेत् प्रमाणं तर्हि तस्य फलं वक्तव्यं। यत्किमपि शास्त्रे वा लोके वा यदा किञ्चित् वयं किमपि कर्तुम् इच्छामः तस्य फलम् अवश्यं भवेत्। इदानीं तर्कभाषा इति ग्रन्थः अस्माभिः पठ्यते। तत् किं फलं पठनस्य? तर्कशास्त्रस्य सामान्यपरिचयः। तदेव अस्य ग्रन्थस्य फलं। तथैव अत्र प्रमाणम् इति उक्तं। प्रमाकरणम् इति तस्य लक्षणमपि उक्तम्। एवं यदि वक्तव्यं तर्हि तस्य फलम् अवश्यं वक्तव्यं खलु इति ग्रन्थकारः वदति। ननु प्रमायाः करणं चेत् प्रमाणं तर्हि तस्य फलं वक्तव्यं। करणस्य फलवत्वनियमात्। भवद्भिः अत्र उक्तं प्रमाकरणम् इति। करणम् इति उक्तं चेत् तस्य फलं भवेदेव खलु, तथा नियमः अस्ति। ग्रन्थकारः वदति सत्यं प्रमैव फलं साध्यम् इत्यर्थः। एतस्य किं प्रयोजनं? फलं किम् इत्युक्ते प्रमा एव फलं। प्रमा नाम का? अग्रे अस्माभिः पुनः पठ्यते एव। प्रमा नाम यथार्थज्ञानम्। एतेन प्रमाणेन, प्रमाणमिति यदस्ति तेन किं प्राप्यते इति चेत् प्रमा एव फलं। यथार्थज्ञानं यदस्माभिः प्राप्यते तदेव फलं। साध्यम् इत्यर्थः। तदेव अस्माभिः साधनीयं, प्राप्तव्यं। यथार्थज्ञानं प्राप्तव्यं। न्यायशास्त्रस्य एतदेव परमं प्रयोजनं। वस्तूनां यथार्थज्ञानं, सम्यक् लक्षणसहितं ज्ञानम् अस्माभिः प्राप्यते। तदेव न्यायशास्त्रस्य मुख्यं प्रयोजनमपि। तद्वदति प्रमा एव फलं साध्यम् इत्यर्थः। साध्यं नाम अस्माभिः प्राप्तव्यमस्ति। किं प्राप्तव्यमस्ति? यथार्थज्ञानं। प्रमा एव, प्रमा नाम यथार्थज्ञानम् अस्माभिः प्राप्तव्यमस्ति। यथा छिदाकरणस्य परशोः छिदैव फलम्। परशुना वयं वृक्षस्य छेदनं कुर्मः। परशो उपकरणस्य उपयोगः वृक्षछेदनाय। छिदाकरणं नाम वृक्षछेदनं परशुना क्रियते। किं फलं तस्य इति प्रश्ने छिदा एव फलं, छिदैव फलं। परशुना यदि वृक्षस्य छेदनं क्रियते प्रयोजनं किं तस्य? छेदनमेव फलं। वृक्षस्य भागकरणमेव प्रयोजनम्। अतः एतस्य प्रमाणम् इति यदुक्तं, किम् एतस्य फलम् इत्युक्ते प्रमा एव फलं। यथार्थज्ञानप्राप्तिः एव फलं। तर्हि यथार्थज्ञानं नाम प्रमा इति उक्तं।
यथार्थज्ञानमिति इतोपि न उक्तम् अस्मिन् ग्रन्थे, अग्रे वदिष्यति। प्रमा एव फलं कस्य? प्रमाणम् इत्यस्य। तर्हि प्रमा नाम का इति प्रश्नः अस्माकम् उदेति। तदा वदति, का पुनः प्रमा यस्याः करणं प्रमाणम्? इदानीं भवद्भिः उक्तं प्रमाकरणं प्रमाणम् इति। प्रमाकरणं प्रमाणम् इति उक्तं, किन्तु प्रमा नाम का इत्येव वयं न जानीमः। प्रमा नाम का इत्येव अस्माकं ज्ञानं नास्ति। तत् सः पृच्छति, का पुनः प्रमा यस्याः करणं प्रमाणं? प्रमाकरणं प्रमाणमिति उक्तं। प्रमा इति काचिदस्ति, प्रमायाः करणं प्रमाणमिति भवन्तः वदन्ति, किन्तु प्रमा नाम का इति वयं न जानीमः। का पुनः प्रमा यस्याः करणं प्रमाणम् उच्यते? तदेव वदामः इदानीं। यथार्थानुभवः प्रमा। यथार्थ अनुभवः एव प्रमा इति उच्यते। अत्र इतोपि विषयद्वयमस्ति, अग्रे पङ्क्तिद्वयमस्ति। यथार्थ इति अयथार्थानाम् अनुभवः नाम इत्यादि, तद् अनन्तरं पश्यामः। अत्र अस्माभिः पठनीयः ज्ञातव्यः मुख्यः विषयः यथार्थ अनुभवः प्रमा। प्रमा नाम का? यथार्थ अनुभवः। तादृशप्रमायाः करणं प्रमाणम्। इदानीं वयं प्रमाणम् इति विषयं पठन्तः स्मः। प्रमाणं नाम किं? प्रमाकरणं प्रमाणम्। प्रमायाः यत् करणं तत् प्रमाणम् इति उच्यते। प्रमा नाम का इति चेत् अत्र उक्तम् इदानीं यथार्थ अनुभवः प्रमा इति। अत्र पङ्क्तिद्वयमस्ति, एतत् किञ्चित् अनन्तरं पश्यामः। एतावता किमुक्तं? प्रमाणम् इति विषयः आरब्धः। प्रमाकरणं प्रमाणम्। प्रमायाः यत् करणं भवति तत् प्रमाणम्। करणं नाम किम् इति अस्माकं सन्देहः भवत्येव। प्रमाकरणं प्रमाणमिति प्रमाणस्य लक्षणम् उक्तं। प्रमा नाम का इति प्रश्नः उत्पन्नः। तस्य उत्तरमुक्तं, यथार्थ अनुभवः प्रमा, तस्य करणं प्रमाणम्। यथार्थ अनुभवः नाम वस्तूनां यथावत् ज्ञानं, निश्चयज्ञानम्। अत्र पुनः करणम् इति पदमस्ति। प्रमा इति विषयः अस्माभिः ज्ञातः। करणं नाम किम् इति प्रश्नः। तदा प्रमाकरणम् इत्यस्य समग्र अर्थः अस्माभिः ज्ञातुं शक्यते। तदेव इदानीं वदति, किं पुनः करणं? साधकतमं करणं। व्याकरणे यदि वयं स्मरामः, साधकतमं करणम् इत्येव सूत्रमस्ति। करणं नाम किं? साधकतमं करणम्। अतिशयितं साधकं साधकतमम्। अत्र तमप्रत्ययः उक्तः साधकतमम् इत्यत्र। अतिशयितं साधकं साधकतमम्। प्रकृष्टं कारणम् इत्यर्थः। कारणानि बहूनि भवन्ति। तेषु कारणेषु यत् साधकतमम्, अतिशयितं साधकं साधकतमम्। कारणानि बहूनि भवन्ति। तेषु कारणेषु यद् अतिशयितं साधकं नाम यद्विना न भवति तादृशम् अतिशयितं साधकम्। किञ्चित् उदाहरणं स्वीकुर्मः चेदेव स्पष्टं भवति। अग्रे प्रायः उदाहरणानि अपि दत्तानि भवन्ति।
तस्मात् पूर्वं सामान्यतः अर्थं जानीमः। करणम् इत्यस्य लक्षणं साधकतमम् इति। साधकतमम् इत्यत्र तमप्रत्ययः उक्तः अस्ति। तमप्रत्ययस्य अर्थः अत्र उक्तः प्रकृष्टम् इति, अत्यन्तं श्रेष्ठम् इत्यर्थः। बहूनि कारणानि भवन्ति, तेषु कारणेषु यद् श्रेष्ठं कारणं भवति, प्रकृष्टं कारणं यद्भवति तदेव करणम् इति उच्यते। अत्र सः साधकतमम् इति उक्तवान्। साधकतमम् इति कथनस्य आवश्यकता का? साधकं करणम् इति पर्याप्तमासीत् खलु इति प्रश्नः। तमप्रत्ययः किमर्थम् उक्तः? अतिशयितं साधकं साधकतमम् इति ज्ञापनाय। बहूनि भवन्ति कारणानि, किन्तु यत् अतिशयितं कारणमस्ति तदेव इति अस्माकं विवक्षा अस्ति। अतः अतिशयितं साधकं साधकतमम्। केवलं साधकम् इति कथनेन यत्किमपि इति अर्थः स्यात्, तथा न। अतिशयितं यत् श्रेष्ठमस्ति, प्रकृष्टम् अस्ति, प्रकृष्टं कारणम् इति वक्तव्यम्। अतः तेन किम् उक्तं? साधकतमं करणम् इति। तस्य विवरणमपि अग्रे अस्ति, तदग्रे पश्यामः। एतावता अस्माभिः प्रमाकरणं प्रमाणम् इत्यत्र प्रमा नाम यथार्थज्ञानं, करणं नाम साधकतमम्। अतः एतादृशं प्रमाकरणं यद्भवति तदेव प्रमाणम् इति ज्ञातवन्तः। अग्रिमासु कक्षासु इतोपि विस्तरेण वयं ग्रन्थम् अग्रे पठामः। इदानीं मङ्गलश्लोकं पुनः वदामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयैषा इति मङ्गलश्लोकः। कक्षायाः आरम्भे अन्ते च मङ्गलश्लोकं वदामः। एतावान् विषयः यः उक्तः, उक्ते विषये कोऽपि सन्देहः अस्ति चेत् कृपया प्रष्टुमर्हन्ति। नमो नमः महोदय। नमो नमः। भाष्यकारः यत् कथयति त्रिविधा चास्य शास्त्रस्य प्रवृत्ति उद्देश्य लक्षणं परीक्षा चेति। सत्यं। तत्र उद्देश्यस्तु लक्षण प्रसंगे भवान् यत् कथयति उद्देश्यस्तु नाम मात्रेण संकीर्तनम्। सत्यं। परन्तु तत्र पाठवत् अस्ति खलु नाममात्रेण वस्तु संकीर्तनम्। हा, समान एव अर्थः। संकीर्तनं वस्तुनः एव संकीर्तनं क्रियते, अतः वस्तु संकीर्तनम् इति समान एव अर्थः। संकीर्तनम् इत्यस्य कथनम् इत्येव अर्थः। कस्य कथनं? वस्तु संकीर्तनं नाम यद् उद्दिष्टमस्ति, कस्मिन् विषये प्रतिपादनं क्रियते, तस्य वस्तुनः कथनम् इत्येव तत्र अर्थः। अस्तु, धन्यवादः। धन्यवादः। अन्येषां सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति, नो चेत् पाठम् अत्र अद्यतनपाठम् उपसंहरामः।
सर्वेभ्यः धन्यवादाः। शुभदिनम्।